मुदाकरस्तमोदकं सदा विमुक्तिसाधकं कलाधरावसन्तकं विलासिलोकरञ्जकम् अनाययैकनायकं विनाशिदेवदैत्यकं नतासुभासुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितर्कभास्वरं नमः सुरारिनिर्जरं नतादिकापदुद्धरं महेश्वरं निधीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरञ्जनं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रसुरक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चिनार्तिमज्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वणं प्रपञ्चनाशभीषणं धनुञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवाररं नितन्तकान्तदान्तकान्तमनन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमनन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेव दन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश।